यतोऽन्वयादितरतो स्वार्थेस्य विघ्नस्वरात् तेने ब्रह्महृदायादि कवये मुह्यन्ति यक्षुरयः तेजो वारिमृणं यथा विनिर्मयो यत्र तिसर्गः धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रद्यतकैतवोऽत्र परमानिर्मत्सरणं सतां वेदं वास्तवमत्र वस्तु शिवनं तापत्रयोन्मूलनम् श्रीमद्भगवते महामुनिकृते किं वा परैरीश्वरः सद्हृदयमरुद्धते हस्तकृत्यभिः शुश्रूषिस्तकरणात् निगमकल्पतरुगलितं फलं सुखमुखात् मितद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरो रसिका भुवि भावुका हरि राम राम राम।